या सत्संस्कृति संप्रदाय जननी या सर्वविद्या प्रसूः या देशस्य जनस्य सर्ववचसां च ऐक्यप्रदानोद्यता या वेदोपनिषत्पुराणचया सत्काव्यश्रिया राजते सा भाषाद्युसदां सदा विजयताम् आचन्द्रतारारुणम्. ప్రియ సంస్కృత విద్యార్థి, ఈ ద్వితీయ ఆవృత్తిలో మనం వయం కిం కుర్మః ఇత్యుక్తే ఏకైకస్మిన్ విభాగే పాఠద్వయం పఠామः. ప్రథమ ఆవృత్తౌ పద్యపాఠద్వయం గద్యపాఠద్వయం ఏకం ఉపవాచకపాఠం పఠితవంతः. ద్వితీయ ఆవృత్తౌ పద్యపాఠద్వయం పఠితవంతः. గద్యపాఠే లక్ష్మీచాంచల్యమితి ఏకం పాఠం పఠితవంతः. ఇదాनीं ద్వితీయం పాఠం పఠామः. పాఠस्य नाम धर्मपरीक्षा. धर्मपरीक्षा इति एतं पाठं श्री लक्ष्मणसूरिमहोदयः लिखितवान्. महामहोपाध्याय पंडितलक्ष्मणसूरिमहोदयस्य जन्म तिरुनल्वेली जनपदे 87-उत्तर-1800 वर्षे पुनल्वेली ग्रामे अभवत्. महामहोपाध्यायः पंडितः लक्ष्मणसूरि महोदय महामहोपाध्याय पंडित लक्ष्मणसूरि महोदयस्य महामहोपाध्याय इति तस्य बिरुदं तद् इन्वर्टेड् कामर्स् मध्ये भवेत्. पंडितः इत्यपि बिरुदमेव. पंडितः इति वयं वदामः. लक्ष्मणसूरिः इति महोदयस्य नाम. तिरुनल्वेली इति तमिळ्नाडुराज्ये एकः जनपदः इत्युक्ते जिल्ला. तस्मिन् जनपदे पुनल्वेली इति ग्रामः. तस्मिन् ग्रामे महोदयस्य जन्म कदा अभवत्? 950-1800 वर्षे. अस्य पिता मुत्तुसुब्बकविः अपि प्रख्यातपण्डितः. महोदयस्य पितृपादाः जनकः मुत्तुसुब्बकविः इति तस्य नाम. सोपि प्रख्यातः पण्डितः अस्ति. एषः महाशयः व्याकरणे वेदान्तशास्त्रे च कृतभूरिपरिश्रमः. एषः महाशयः इत्यस्य कः अर्थः? लक्ष्मणसूरिः इति महोदयः. लक्ष्मणसूरिः व्याकरणशास्त्रे वेदान्तशास्त्रे च निष्णातः अस्ति. भूरिपरिश्रमं कृतवान्. तत्र अत्यन्तं परिश्रमः इत्युक्ते अत्यन्तं पठितवान्. तत् द्वयं नैपुण्यं सम्पादितवान्. संस्कृतसाहित्ये मल्लिनाथ अनुयायी इति च प्रसिद्धिं प्राप्तवान्. मल्लिनाथः इति सः बहूनां काव्यानां व्याख्यानं लिखितवान्. विशेषतः पंचमहाकाव्यानां प्रामाणिकं व्याख्यानं मल्लिनाथस्यैव.
अतः तस्य एका सरणि अस्ति, सरणिः, मल्लिनाथस्य एका सरणिः अस्ति। तां सरणिम् अनुसरति लक्ष्मणसूरिमहोदयः इति अर्थः। अनेन महोदयेन रामायणसङ्ग्रहः, भारतसङ्ग्रहः, नलोपाख्यानसङ्ग्रहः, भीष्मविजयः इत्यादि इत्यादि गद्यकाव्यानि, भगवत्पादाभ्युदयः, कृष्णलीलामृतम् इति महाकाव्यद्वयं डेल्ही साम्राज्यं, पौलस्त्यवधं, घोषयात्रा इति नाटकत्रयं, दशोपनिषत्कारिकाः इति वेदान्तशास्त्रग्रन्थाश्च विलिखिताः। एवं रूपेण गद्यकाव्यानि, पद्यकाव्यानि, वेदान्तग्रन्थाः एवं विभिन्नरूपेण महोदयः रचनाः कृतवान् अस्ति। धर्मपरीक्षाख्यः प्रस्तुतपाठ्यभागः भारतसङ्ग्रहस्य महाप्रस्थानस्वर्गारोहणपर्वयोः स्वीकृतः। इदानीन्तनपाठः कः? धर्मपरीक्षा इति पाठः। धर्मपरीक्षा इति एतं पाठं लक्ष्मणसूरिमहोदयेन विरचितात् महाभारतसङ्ग्रहात् महाप्रस्थान स्वर्गारोहणपर्वयोः स्वीकृतः। महाप्रस्थानपर्व, स्वर्गारोहणपर्व इति पर्वद्वयतः एषः पाठ्यभागः स्वीकृतः। न जातु कामान् न भयान्न लोभात्, धर्मं त्यजेत् जीवितस्यापि हेतोः। न जातु कामान् न भयान्न लोभात्, धर्मं त्यजेत् जीवितस्यापि हेतोः। भयात् धर्मं न त्यजेत्, जातु एकवारमपि, जातु कदापि एकवारमपि, कामात् कामवशात् धर्मस्य त्यागः न करणीयः, भयात् भयवशात् धर्मस्य त्यागः न करणीयः, लोभात् आशया धर्मस्य त्यागः न करणीयः, जीवितस्यापि हेतोः, कदाचित् मरणं संभविष्यति इति धर्मस्य त्यागः न करणीयः। जीवितस्य हेतोः इत्युक्ते प्राणस्य संस्थापनार्थं, ప్రాణాలను నిలబెట్టుకునేందుకు ధర్మస్య త్యాగः न करणीयः। कामात्वा भयात्वा लोभात्वा प्राणस्य कारणतः वा धर्मं न त्यजामः, न त्यजेत् इत्यस्याः आर्योक्तेः मूर्तिमान् विराजते युधिष्ठिरः। युधिष्ठिरः धर्मराजस्य परिचयार्थम् एतद् सुभाषितम् उक्तवन्तः। तत्र कामात् लोभात् भयात् प्राणहानेः कारणतः वा धर्मस्य त्यागः न करणीयः इति सिद्धान्तस्य बद्धः अस्ति युधिष्ठिरः। तादृश युधिष्ठिरस्य अत्र धर्मपरीक्षा अस्ति। युधिष्ठिरः धर्मराजः इत्यपि तस्य नाम श्रूयते अस्माकं। ततः वयं ఒక్కసారి
ఆ నెంబర్ ఒక్కసారి చెప్పరా? నవపంచ నలపంచ కిమస్తి అమ్మా? ఫస్ట్ లైన్ లో నెంబర్ ఉంది సార్, ఆయన నవపంచాశత్ ఉత్తర అష్టాదశశతతమే వర్షే. అష్టాదశ సమయం వస్తుంది. ఓకే సార్, థ్యాంక్ యూ సార్. రాజాతు పృథివీలలామభూతస్య కృష్ణస్య వియోగం కృష్ణద్వైపాయనస్య నియోగం భ్రాతॄణాం ఉద్యోగం చ పునః పునః విమృశ్య స్వయమపి జాతవైతృష్ణ్యో మహాప్రస్థానాయ మతిం చక్రే. రాజా రాజా ఇత్యుక్తే యుధిష్ఠిరः పృథివీలలామభూతస్య పృథివీలలామः సమగ్రస్య భూమండలస్య లలామः అలంకారభూతస్య లలామభూతస్య అలంకారభూతస్య కృష్ణస్య. శ్రీకృష్ణः कीदृशः? सः न केवलं भूमण्डलस्य 14 भुवनानामपि स एव अलङ्कारप्रायः. तादृशस्य श्रीकृष्णस्य वियोगं तदा महाभारते कः एषः पर्व? महाप्रस्थानपर्व इत्युक्ते तदा कृष्णः अपि नासीत् एतैः सह. अतः कृष्णस्य वियोगः, कृष्णस्य वियोगं कृष्णद्वैपायनस्य नियोगं. कृष्णद्वैपायनः कः? व्यासः. कृष्णद्वीपे निवासं करोति इति कृष्णद्वीपे जन्म प्राप्तवान् इति कृष्णद्वैपायनः इति तस्य नाम. सः नियुक्तिं कृतवान्, भवान् अत्र महाराजा भवतु, एवं धर्मान् पालयतु, एवं भवतु, एवं भवति. व्यासमहर्षिः नियोगं कृतवान्. तस्मिन् कार्ये अस्ति युधिष्ठिरः. भ्रातॄणाम् उद्योगं, स्वसहोदराणाम् उत्तुयोगम्, उन्नतस्थितिं पुनः पुनः भूयः भूयः विमर्श्य चिन्तनं कृत्वा. कृष्णः निर्गतः अस्ति, तस्य वियोगम् अनुभवति धर्मराजः. सः यावत्पर्यन्तम् अस्ति तावत्पर्यन्तम् अत्यन्तं धैर्येण अस्माकं कृष्णः अस्ति, सः रक्षति. धर्मसन्देहः भवति चेत् सः बोधयति अस्मान्. सर्वदा जीवने सः मार्गदर्शनं करोति इति चिन्तनेन आसन्. इदानीं सः कृष्णः नास्ति. कृष्णद्वैपायनः व्यासमहर्षिः यत् नियोगं कृतवान् तस्य तदपि कार्यं समाप्तं. सम्यक् प्रजाः परिपालिताः, प्रजानां पालनं सम्यक् कृतवान्. तदनन्तरम् अन्यजनाः अपि, पौत्राः अपि, अभिमन्योः पुत्रः पौत्रः खलु, पौत्राः अपि इदानीं राज्यं पालयितुं समर्थाः आसन्. अतः स्वयमपि जातवैतृष्ण्यः, स्वयमपि तस्यापि किं जातम् इत्युक्ते जातवैतृष्ण्यः. वितृष्णा नाम तृष्णाराहित्यम्, आशाराहित्यं, वैराग्यं, जातवैराग्यः इत्यर्थः. जातवैतृष्ण्यः नाम जातवैराग्यभावः. युधिष्ठिरः महाप्रस्थानाय, निर्गमनाय मतिं चक्रे,
बुद्धिं कृतवान् चिन्तनं निर्णयं कृतवान् इत्यर्थः। मतिं चक्रे మతిని చేశాడు, బుద్ధిని చేశాడు ఇత్యస్య కः అర్థः నిర్ణయం చకార ఇత్యర్థः। నిర్ణయం స్వీకృతవాన్। కస్మిన్ విషये సः ప్రస్థానం ఇత్యస్య ప్రయాణం ఇత్యర్థः। మహాప్రస్థానం ఇత్యస్య ఊర్ధ్వలోకగమనం ఇత్యర్థः। పునః ఆగమనం నాస్తి। దివం గచ్చతి ఇత్యస్య మహాప్రస్థానం ఇది వ్యవహారः। మహాప్రస్థానం దీర్ఘనిద్ర పంచత్వం గచ్చతి, दिवं गच्छति, स्वर्गस्थः, ये सर्वं पर्यायपदानि। महाप्रस्थानम् इत्यस्य महाप्रयाणम् इत्यर्थः। महाप्रयाणम् इत्युक्ते परलोकगमनमेव। वयम् आगतवन्तः भूलोकं प्रति, सम्यक् अध्ययनं कृतवन्तः, परिपालनं कृतवन्तः, धर्मस्य प्रतिष्ठां कृतवन्तः, भगवतः कार्यं समाप्तं। भगवतः कार्यं धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। धर्मसंस्थापनमेव भगवतः कार्यं, तदेव मानवानामपि कार्यं। भगवान् स्वयम् आगत्य धर्मसंस्थापनं न करोति, अत्र विद्यमानमानवैः कारयति। अतः भगवान् तत्र स्थित्वा पाण्डवैः युद्धं कारितवान्। अतः चिन्तयति धर्मराजः, अस्माकं कार्यं समाप्तं, महाप्रस्थानं कुर्मः इति। महाप्रस्थानं कर्तुं सः मतिं चक्रे निर्णयं स्वीकृतवान्। तथा निश्चितार्थः सः पौत्रं परीक्षितं राज्ये अभिषिच्य वेश्यापुत्रं युयुत्सुं तस्य गोप्तारं कृपं विद्यासु विनेतारं च विधाय आनुपूर्व्यानुव्रजद्भिः भीमादिभिः अनुजैः भार्यया केनचिच्छुना च अनुव्रज्यमानः उदीचीं दिशं प्रति प्रवव्राज। वव्राज इत्युक्ते चलति इत्यर्थः। गच्छन् अस्ति, गच्छति। प्रव्राज इत्युक्ते पुनः नागच्छति इत्यर्थः। प्रव्रजनं विशेषरूपेण गमनम् इत्यर्थः। सः तथा निश्चितार्थः, आगतवन्तः वयं, सर्वेषां कार्यं समाप्तं, वयं गच्छामः, महाप्रस्थानं कुर्मः इति निश्चितार्थः निर्णयं स्वीकृतवान् सः धर्मराजः। पौत्रं परीक्षितं। पौत्रः पुत्रस्य पुत्रः, पुत्रः अभिमन्युः, तस्य पुत्रः परीक्षितः। तं राज्ये अभिषिच्य, तस्य राज्याभिषेकं कृत्वा सिंहासनं तस्य अधीनं कृत्वा वेश्यापुत्रं युयुत्सुं तस्य गोप्तारं कृत्वा, गोप्तारं संरक्षकं, गोप्तारम् इत्यस्य संरक्षकम् इत्यर्थः। युयुत्सुः इति एकः राजपुरुषः। तं किं कृतवान्? भवान् एतस्य परीक्षितस्य संरक्षकः भवतु, भवान् एतस्य संरक्षणं करोतु इति युयुत्सुं संरक्षणे स्थापितवान्। युयुत्सुः वेश्यापुत्रः इति। विद्यासु विनेतारं, बहुविध विद्याः जानाति, विद्यासु शिष्यान् नयति इत्युक्ते शिष्यान् उन्नयति इति। उपरि उपरि नयति, तादृश उत्तमः अस्ति कृपः।
कृपं विद्यासु विनेतारमपि एतस्य संरक्षणे स्थापयित्वा ఆనుపూర్వ్యా వ్రజద్భిః. ఆనుపూర్వి ఒక వరుస క్రమేణ శ్రేణీక్రమేణ అనువ్రజద్భిः. పురతः ధర్మరాజः గచ్చతి, తమ్ అనుసృత్య భీమः, భీమమనుసృత్య అర్జునः, అర్జునమనుసృత్య నకులः, నకులం అనుసృత్య సహదేవः, ఏతాన్ సర్వాన్ అనుసృత్య పృష్ఠతः ద్రౌపది. ఏతద్ ఆనుపూర్వ్యా అనువ్రజద్భిः ఇత్యस्य అర్థः. ఆనుపూర్వీ క్రమేణ వరుసక్రమేణ శ్రేణీక్రమేణ గచ్చन्तः ఆసన్. తదా భీమాదిభిः అనుజైः భార్యया. ఆనుపూర్వీ అనుసారం భీమాదయः తస్య భార్య ద్రౌపది ధర్మరాజం అనుగచ్చन्ति. ధర్మరాజः అరే భూలోకే అస్మాకం జీవనం పర్యాప్తం, అస్మాకం జీవనేన పర్యాప్తం, వయం సర్వే స్వర్గం గచ్చామः ఇత్యుక్తే అగ్రజ తథైవ వయం గచ్చామः इति वदन्ति. सर्वे युधिष्ठिरः यद्वदति तद्वाक्ये तेषां श्रद्धा अस्ति, तदेव ते कुर्वन्ति, अनुसरन्ति. युधिष्ठिरः मास्तु इत्युक्ते मास्तु, करोतु इत्युक्ते कुर्वन्ति. एवं रूपेण वयं सर्वे स्वर्गं गच्छामः, अस्माकं जीवनं समाप्तम् इति वदति. पुरतः धर्मराजः गच्छति, तस्य पृष्ठतः एते सर्वे क्रमशः गच्छन्ति. केनचित् शुना च अनुव्रज्यमानः. केनचित् शुना, कश्चन शुनकः, कुक्कुरः अपि एतान् अनुसृत्य आगच्छति. शुनकः अपि स्वर्गं प्रति गच्छति, एतैः सह गच्छति. उदीचीं दिशम्, उदीची इत्युक्ते उत्तरादिक्, उत्तरां दिशं प्रति प्रव्राज. सः चलित्वा पुरतः गतवान्. तस्य पृष्ठतः भीमः, अर्जुनः, नकुलः, सहदेवः, द्रौपदी, शुनकः. एते एते धर्मराजस्य पृष्ठतः गच्छन्ति. सर्वे च उत्तरां दिशम् उद्दिश्य प्रचलितवन्तः. तथा प्रव्रजत्सु तेषु पथि पावकेन अर्जुनात् गाण्डीवे प्रतिगृहीते. मेरोरुपकण्ठे निपतितां द्रौपदीं वीक्ष्य आर्य तथा प्रव्रजेत्सु, तथा तेन प्रकारेण प्रव्रजेत्सु एवं महाप्रस्थानं कुर्वत्सु पाण्डवेषु पथि मार्गे पावकेन अग्निना पाण्डवस्य गाण्डीवे प्रतिगृहीते. कस्य अर्जुनस्य, अर्जुनात् अर्जुनः अस्ति खलु, अर्जुनस्य हस्ते धनुः भवति, तस्य नाम गाण्डीवम् इति. श्रीरामस्य धनुषः नाम कोदण्डमिति. एवम् एकैकस्य विष्णोः धनुषः नाम स्याङ्गम् इति. शिवस्य धनुषः नाम पिनाकम् इति.
एवम् एकैकस्य धनुषः एकं नाम अस्ति। इदानीम् अर्जुनस्य समीपे गाण्डीवमस्ति। तत् गाण्डीवम् अग्निदेवः अर्जुनाय दत्तवान् पूर्वम्। इदानीम् अर्जुनः स्वर्गं गच्छति खलु, अतः पथि मार्गमध्ये अग्निदेवः आगत्य बाबू मम गाण्डीवं ददातु इति पृष्ट्वा प्रतिग्रहीतवान्, వెనక్కి తీసుకున్నాడు। కదాచిత్ దత్తవాన్ ఇదానీం ప్రతిగ్రహీతవాన్। ఏవం పథి పావకేన అర్జునాత్ గాండీవే ప్రతిగృహీతే, గాండీవం స్వీకరించగా ఏతత్ సర్వమపి సతి సప్తమే। మేరోరుపకంఠే, మేరు पर्वतः సువర్ణ पर्वतः బంగారు కొండ మేరు पर्वतः इत्युक्ते तस्य उपकण्ठे नाम समीपे पतितां द्रौपदीं वीक्ष्य, द्रौपदी देवी पतितवती, स्वर्ग आरोहणम् एवं उत्तरदिशि स्वर्गस्य आरोहणं कुर्वन्ति। उत्तरदिशि स्वर्गलोकः भवति, दक्षिणदिशि नरकलोकः भवति। एवम् आरोहणसमये मेरुपर्वतस्य समीपे एव द्रौपदी पतितवती। द्रौपदीं वीक्ष्य दृष्ट्वा भीमः पृच्छति युधिष्ठिरम्, आर्य केन कर्मणा भुवि पतितेयं वराकी कृष्णा इति पृच्छति भीमे। आर्य अग्रज, केन कर्मणा एषा भूमौ पतितवती अस्माकं भार्या द्रौपदी, किं तादृशं पापकार्यं किं कृतवती एषा? केन पापकर्मणा एषा भुवि पतिता, भूमौ पतितवती एषा, एषा वराकी, एषा दुष्टा इत्यपि वदति। ఈ దుష్టురాలు ఏమి పాపం చేసిందని పడిపోయింది భూమిపైన इति भीमः पृच्छति भीमे। एवं भीमः युधिष्ठिरं पृष्टवान्। तदा गच्छन्नेव युधिष्ठिरः प्रत्याह, युधिष्ठिरः गच्छन्नेव, मध्ये सः न स्थगितवान् स्वगमनम्। एवं गच्छन् भाषणं करोति, भद्रा पंचस्वस्मासु पतिषु धनञ्जये अस्याः अभिमानः तेनैव भ्रष्टा इति। वयं पञ्चजनाः एतस्याः पतयः, भर्तारः वयं पञ्चजनाः, किन्तु एषा अर्जुने अत्यन्तम् अभिमानं दर्शयति। अतः एषा स्वर्गारोहणार्थम् अर्हा नास्ति, तदर्थं पतितवती। पञ्चभर्तारः इत्युक्ते पञ्चसु अपि समानरूपेण प्रीतिः स्यात्, किन्तु एषा अर्जुने एव अधिकप्रीतिमती अस्ति इति कारणतः सा पतितवती इति युधिष्ठिरः द्रौपद्याः पतनकारणं भीमं प्रति वदति। अनन्तरं किं जातं? ततश्च गच्छतामेव तेषां क्रमेण सहदेवादिषु पतितेषु गच्छेत्सु च शेषेषु तत्पतनकारणं भीमेन पृष्टः युधिष्ठिरः स्वयं गच्छन्नेव प्राज्ञं मन्यत्वं सहदेवस्य, रूपवन्मानित्वं नकुलस्य। एवं
ते पुरतः चलन्तः आसन्, सहदेवः पतितवान्। भीमः पृष्टवान् सहदेवः किमर्थं पतितवान् इति। ततश्च गच्छताम् तेषाम् एवं गच्छन्तः आसन् ते क्रमेण सहदेवादिषु क्रमेण पतितवन्तः, एकस्य अनन्तरम् एकः सहदेवः पतितवान्। तदा गच्छत्सु शेषेषु अवशिष्टाः ये सन्ति ते गच्छन्तः आसन्। सुदीर्घं वाक्यं सतिसप्तम्याम् उक्तवान् अस्ति अत्र लक्ष्मणसूरिमहोदयः। तत्पतनकारणं भीमेन पृष्टः युधिष्ठिरः, किमर्थं सः पतितवान् इति पतनकारणं पृष्टवान्। स्वयं गच्छन्नेव युधिष्ठिरः मध्ये न स्थगितवान् गमनं, स्वयं गच्छन्नेव भाषणं करोति। प्राज्ञं मन्यत्वं सहदेवस्य, अहमेव पंडितः, सर्वम् अहं जानामि इति सहदेवः चिन्तयति। सहदेवः उत्तमः एव, किन्तु सः सर्वम् अहं जानामि, अनन्तरम् एतद् भविष्यति, अनन्तरम् एवं भवति, सः एतादृशः, एषः एतादृशः, अहं सर्वं जानामि इति सः चिन्तयति। अतः सः पतितवान्। अनन्तरं गच्छत्सु शेषेषु प्राज्ञं मन्यत्वं, पंडितं सः प्राज्ञः नास्ति तथापि चिन्तयति, अतः प्राज्ञं मन्यः इति वदन्ति तं। పండితుడు కాకపోయినా పండితుడిని నేను అని అనుకునేవాడిని పండితం మన్యమానః అని అంటారు. అత్ర ప్రాజ్ఞం మన్యత్వం రూపవన్మానిత్వం నకులస్య. सहदेवस्य अनन्तरं नकुलः पतितवान्. नकुलः किमर्थं पतितवान् इति पृष्टवान्. तदा उक्तवान् सः रूपवन्मानित्वम्, अहम् अत्यन्तं रूपवान्, बहु सुन्दरः अस्मि अहम् इति नकुलः चिन्तयति. अतः तस्य कारणतः सः स्वर्गारोहणं कर्तुं न शक्नोति, अतः पतितवान्. एकाहेन सर्वं परबलं स्यातयामि इति वृथा प्रतिज्ञा कारणम् अर्जुनस्य च क्रमेण दोषं व्याचचक्षे. अर्जुनः किमर्थं पतितवान् इति क्रमेण एकैकः पतन् अस्ति, भीमः पृच्छन् अस्ति, युधिष्ठिरः वदन् अस्ति. किमर्थम् अर्जुनः पतितवान् इति उक्तवान्. एकाहेन सर्वं परबलं स्यातयामि. एकस्मिन्नेव दिवसे प्रातः आरभ्य सायङ्कालपर्यन्तं शत्रुसैन्यं सर्वमपि अहं नाशयामि इति प्रतिज्ञां कृतवान् अर्जुनः. किन्तु 18 दिनानि युद्धं कृतवन्तः एते. अर्जुनः एकः समग्रं शत्रुसैन्यं एकस्मिन् दिवसे नाशयितुं शक्नोति किम्? नैव. तर्हि तादृश किं वदामः गर्वमस्ति अर्जुनस्य. अहं महावीरः अस्मि, भीष्मः, कर्णः, कृपः, एतादृशाः भीष्मः, कर्णः, द्रोणः, एतादृशाः अतिरथमहारथाः सन्ति चेदपि अहं युद्धं कर्तुं शक्नोमि इति अतिविश्वासेन सः एकस्मिन्नेव दिवसे अहं सर्वं शत्रुसैन्यं नाशयामि इति प्रतिज्ञां कृतवान्. तथा न करणीयमासीत् इति कारणतः सः पतितवान्. इति वृथा प्रतिज्ञा कारणं व्यर्थप्रतिज्ञां कृतवान्. व्यर्थप्रतिज्ञा इत्युक्ते तथा नाभवत् खलु.
एषः यथा प्रतिज्ञां कृतवान् तथा एकस्मिन् दिवसे युद्धं नाभवत्। बहुकाल 18 दिनानि युद्धं प्राचलत्। व्याचचक्षे उक्तवान् इत्यर्थः। तावत् स्वयं भुवि पतितः भीमः आर्या केन दोषेण ममायं भ्रंशः इत्युच्चैः पृच्छन् गच्छतैव तेन आख्यायि। इदानीं कः अस्ति? द्रौपदी पतितवती, अर्जुनः, नकुलः, सहदेवः त्रयः पतितवन्तः, युधिष्ठिरः, भीमः द्वौ गच्छतः, शुनकः अपि। इदानीं भीमः अपि पतितवान्। पतित्वा पतितः भीमः स्वयं भुवि पतितः, स्वयं भूमौ पतितवान् अस्ति भीमः। सः पृच्छति, आर्या केन दोषेण ममायं भ्रंशः, मम अयं भ्रंशः, अहम् एवं रूपेण भ्रष्टः अस्मि, केन दोषेण, कं दोषमहं कृतवान् इति एषः पतितवान् उच्चैः पृष्टवान्। इत्युच्चैः पृच्छन्, एवम् उच्चैः सः पृष्टवान्। गच्छता एव युधिष्ठिरः गमनं कुर्वन्नेव एवम् उक्तवान्, भद्रा भीम त्वमतिभोजनः, त्वं बहु खादति, सर्वदा खादनमेव चिन्तयति। तत्र खादामि, अत्र खादामि, अन्यत्र खादामि, रात्रौ किं खादामि, इदानीं किं खादामि इति एवं सर्वदा भोजनं करोति। अतिभोजनः अस्ति। परबलम् अविज्ञायैव स्वबलस्ल्यागी इति कारणद्वयमस्ति। एकम् अधिकभोजनं करोति, द्वितीयं परबलं, शत्रूणां शक्तिं, पर इत्यस्य शत्रु इत्यर्थः, परबलं शत्रूणां शक्तिम् अविज्ञाय एव, अज्ञात्वा एव स्वबलस्न्यागी। वयम् एतादृशबलवन्तः, ताः विद्याः जानीमः, एतादृशयुद्धनैपुण्यम् अस्ति अस्माकं, वयम् इन्द्रं जेतुं शक्नुमः, तं जेतुं शक्नुमः। एतादृशरूपेण स्वपक्षस्य श्लाघनं करोति। प्रथमं किं करणीयमस्ति? शत्रोः शक्तिः कीदृशी इति ज्ञातव्यं। शत्रूणां समीपे कीदृशाः वीराः सन्ति, ते कासु कासु युद्धविद्यासु निपुणाः, तेषां समीपे कीदृशानि अस्त्राणि सन्ति इत्यादि विषये ज्ञानं प्राप्नुयात्। चिन्तनं कृत्वा अनन्तरं स्वकीयपक्षे के सन्ति, ते कीदृशवीराः इति तदा चिन्तनं करणीयम्। एतद्विना स्वपक्षस्य शत्रुपक्षस्य शक्तिम् अज्ञात्वा एव स्वपक्षस्य संकीर्तनं करोति भवान् इति एकः दोषः अस्ति। तदर्थं पतितवान्। स्वबलश्लाघी, स्वस्य शक्ति, स्वशक्तेः श्लाघं करोति, संकीर्तनं करोति भवान् इति दोषद्वयं सूचितवान्। अयमेव दोषस्ते पतनहेतुः, अयमेव भवतः पतनकारणम् एतदेव इति सूचितवान्। स्वाकेवलम् एकाकिनं यान्तं तम् अनुसरति स्म।
యాంతం ఏకాకినం గచ్చంతం ఏకాకినం యుధిష్ఠిరం శునకः కేవలం అనుసరతి స్మ, అనుసరన్ గచ్చతి స్మ. ఇదాनीं ద్రౌపదీ, సహదేవः, నకులः, అర్జునः, భీమः अभवन्. एते सर्वेपि पतितवन्तः. युधिष्ठिरः एकः गच्छन् अस्ति, शुनकः एकः तम् अनुसृत्य गच्छति. तदनु शक्रो दिव्येन विमानेन वैमानिकैश्च तस्य पुरतः प्रादुर्भूय राजन् अजातशत्रो आरोहेदं यानं तव सुकृतैः प्रीणितोऽहं त्वां मल्लोकं निनीयुरागतोऽस्मि इति तं प्रोवाच. एवं शक्रः इन्द्रः, अनन्तरम् इन्द्रः आगतवान्. कथम् आगतवान्? दिव्येन विमानेन, अत्यन्तं श्रेष्ठेन विमानयानेन आगतं. विमानमिति संस्कृतपदं, व्योमयानमित्यपि नाम अस्ति, विमानमिति संस्कृतपदमेव. विमानयानेन वैमानिकश्च, तत्र विमाने ये कार्यं कुर्वन्ति ते वैमानिकाः, तैश्च आगत्य पुरतः प्रादुर्भूय, प्रत्यक्षीभूय अत्यंत विनयेन भाषणं करोति. राजन् अजातशत्रो, राजन् संबोधनं, हे राजन्, हे राजानो, हे राजानो. अजातशत्रो, धर्मराजस्य शत्रवः न सन्ति, अतः अजातशत्रुः धर्मराजः. दुर्योधनं धर्मराजः एषः मम शत्रुः इति कदापि न चिन्तितवान्, एषः मम सोदरः इत्येव चिन्तितवान्. दुर्योधनः चिन्तितवान् धर्मराजः मम शत्रुः इति. अतः अजातशत्रो आरोहेदं यानम्, इदं यानम् आरोह, एतद् विमानयानं भवतः कृते अहम् आनीतवान्, एतद् विमानयानं भवान् आरोहतु इति उक्तवान्. तव सुकृतैः, तव पुण्यैः, पुण्यकार्यैः, भवतः पुण्यकार्यैः प्रीणितः अहम् अत्यन्तं प्रीतः, प्रीणितः प्रीतिं प्राप्तवान् अहं. त्वां मल्लोकं, भवन्तं मम लोकं, स्वर्गलोकं, देवलोकं प्रति निनीयुः, स्वीकृत्य गच्छामि इति आगतोऽस्मि, भवतः समीपम् अहम् आगतवान् इति तं प्रोवाच. धर्म युधिष्ठिरम् उक्तवान्. पश्यतु, देवादिदेवः अस्ति सः इन्द्रः. इन्द्रः नाम कः? देवानामपि राजा अस्ति. तादृशः इन्द्रः एकं दिव्यं विमानं स्वीकृत्य, तत्र वैमानिकाः, विमाने ये कार्यं कुर्वन्ति ते वैमानिकाः, तानपि स्वीकृत्य धर्मराजस्य अभिमुखम् आगत्य, हे अजातशत्रु राजन्, भवान् आरोहतु एतद् यानं, भवतः कृते एतद् यानम् आनीतवान् अस्मि, भवतः पुण्यकार्यैः वयम् अत्यन्तं प्रीताः स्मः, आगच्छतु आगच्छतु इति आह्वानं करोति, स्वागतं करोति इन्द्रः. स तु साञ्जलिः प्रणम्य प्रत्याह. सः धर्मराजः साञ्जलिः एवं अंजलिं कृत्वा प्रणम्य नमस्कारं कृत्वा तं प्राह.
పెద్దలు కనిపిస్తే నమస్కారం చేస్తారు. నమస్కారం చేయడం మంచి పద్ధతి. ఇంకా చెప్పాలంటే పాదాభివందనం అత్యుత్తమ పద్ధతి. మాతా పితా గురుః దేవః ఏతేభ్యః చతుర్భ్యః నమస్కారः నాస్తి, సాక్షాత్ పాదాభివందనమేవ. మాతా పితా గురుః దేవః. అనంతరం సంభాషణసమये तेषां सविधे एवं स्थितिः अंजलिः. अंजलिः नाम दोसिलि. एवं स्थित्वा इदंडी एवं रूपेण वयं भाषणं कुर्मः चेत् एषा मुद्रा विनयमुद्रा. एवं अंजलिकरणम् अथवा हस्तद्वयस्य पुटीकरणम्, उत्तरीयस्य कटिबन्धनं, किरीटस्य त्यागः, पादरक्षयोः त्यागः. अस्माकं संप्रदाये तु युतकस्यापि त्यागः. గురువుగారి ఎదురుగా చొక్కా వేసుకొని ఉండకూడదు. గురువుగారి ఎదురుగా చొక్కా వేసుకున్నాడంటే అది నేరము. మా సంప్రదాయంలో చొక్కా లేకుండా ఉత్తరీయం కూడా నడుముకు కట్టుకోవాలి. ఉత్తరీయం నడుము కట్టుకోవాలి, చొక్కా లేకుండా. ఇవన్నీ వినయమును ప్రదర్శించే పద్ధతులు. ఈ కాలంలో శిష్యులు ఉన్నారు, గురుగారు కనిపిస్తే పలకరించరు. అసలు ముందు నమస్తే గురుగారు బాగున్నారా ఒక్క మాట పలకరించాను. గురుగారే వాళ్ళని వెళ్ళగానే క్లాసులోకి వెళ్ళగానే సర్వేభ్యः సుప్రభాతం ఉపవిశन्तు అహం పాఠస్య ఆరంభం కరోమి ఏవ ఉక్త్వా పాఠం వదతి. కాలस्य महिमा किमपि कर्तुं न शक्नुमः. किन्तु धर्मराजः अत्यन्तं विनयितः, तस्मै प्रणामादिकं कृत्वा साञ्जलिः एवं दोसिलि वग्गि किं वदति सः, भगवन् यदि मयि भवान् प्रीतः तर्हि मम भ्रातृभिः भार्यया च सहैव मम स्वर्गे वासः अस्तु. भगवन् संबोधनमपि अत्यन्तं श्रेष्ठं संबोधनं करोति भगवन् इति. यदि ఒకవేళ भवान् मयि प्रीतः, भवतः मम विषये भवतः प्रीतिः अस्ति चेत् भ्रातृभिः भार्यया मम सहोदरैः सह भार्यया द्रौपद्या सह एव मम स्वर्गे वासः अस्तु. अहं स्वर्गे वासं कर्तुम् इच्छामि. न ह्येकप्राणान् एकार्थांश्च तान् विहाय स्वसुखम् अभिलषति मे चेतः. मे चेतः मम चित्तं मम मनः ఏకప్రాణాన్ ఒకటే ప్రాణం. అస్మాకం సహోదరాణం భార్యాయాः ద్రౌపద్యాశ్చ ఏకः एव ప్రాణः. ఏకార్థాశ్చ ఏకమేవ ప్రయోజనం యద్వా భవతు. అర్థः నామ ప్రయోజనం ఇత్యర్థः. ఏకార్థాः వయం సర్వేపి ఏకం ప్రయోజనం ఉద్దిశ్య एव कार्यं कुर्मः. तादृशान् तान् विहाय एवं भ्रातरः भार्या तान् त्यक्त्वा स्वसुखम् अहम् एकाकी सुखं प्राप्तुं न अभिलषति मम चेतः. मम मनः न अङ्गीकरोति, न इच्छति.
तैः सहैव स्वर्गो नरको वा अविभज्य भोक्तव्य इति मे निश्चयः। तैः सह एव भ्रातृभिः भार्यया सह एव स्वर्गः भवतु वा अथवा नरकः भवतु, स्वर्गलोकः अस्तु नरकलोकः अस्तु, सुखं वा भवतु दुःखं वा भवतु, तैः सह एव अहम् अनुभोक्तुम् इच्छामि। किन्तु तान् विहाय स्वर्गो भवतु अहं सुखं प्राप्तुं न इच्छामि इति मे निश्चयः, मम निर्णयः। इत्युक्ते तान् विना अहं स्वर्गलोकं न आगच्छामि इति अर्थः। तदेव तमेव विषयम् एवं रूपेण वदति सः। अतः प्रसीद, अतः भवान् अस्माकं विषये अनुग्रहं करोतु। प्रसीद नाम अनुग्रहं करोतु। तत् श्रुत्वा मघवा प्रत्याह, तत् श्रुत्वा एतत् सर्वं निशम्य मघवा इंद्रः प्रत्याह बदलु पलिकेनु, समाधानम् उक्तवान्। ननु राजन् पूर्वमेव गता हि ते भ्रातरः भार्या च स्वर्गं, तव गुणैः प्रीणितोऽहं सशरीरं त्वां नेतुमाशंसे। सः निवेदनं करोति, ननु राजन्, हे राजन्, हे धर्मराजा, ते भ्रातरः भार्या च, भीमः अर्जुनः नकुलः सहदेवः द्रौपदी च पूर्वमेव नीकण्ठे मुन्दे स्वर्गं प्राप्तवन्तः, स्वर्गं गताः। ते भवतः अपेक्षया पूर्वमेव स्वर्गं गताः, ते सर्वे स्वर्गे एव सन्ति। भवन्तं सशरीरं, ते यदा पतितवन्तः तदा मरणं गतवन्तः, पतित्वा तत्रैव मृत्युं प्राप्तवन्तः। मृत्युं प्राप्तवन्तः चेत् साक्षात् एकनिमेषात्मककाले स्वर्गं प्रति गच्छति। तथा ते सर्वेपि आगतवन्तः इति वदति एषः कः, इन्द्रः। ननु पूर्वमेव गताः ते भ्रातरः भार्या च स्वर्गं, तव गुणैः प्रीणितोऽहं। भवतः समीपे अत्यन्तं सुगुणाः सन्ति, तैः सुगुणैः अहम् अत्यन्तं सन्तुष्टः अस्मि, प्रीतः अस्मि। अतः अहं भवन्तं सशरीरं, एतेन मानवशरीरेण सह स्वर्गं प्रति नेतुम् इच्छामि। अतः निश्शङ्कम् आरोहेदं विमानं, निश्शङ्कं सन्देहं विना, कोऽपि सन्देहः मास्तु, विना सन्देहं एतद् विमानं भवान् आरोहतु इति पुनः प्रार्थितवान् इन्द्रः। तदा एवं प्रोत्साहितोपि स असम्भ्रान्तः प्राह। एवं प्रोत्साहितः, एवं रूपेण प्रोत्साहनं करोति इन्द्रः, प्रेरयति इन्द्रः, विमानम् आरोहतु विमानम् आरोहतु। तथापि पुनः धर्मराजः असम्भ्रान्तः, भ्रान्तिः नास्ति, तथापि एवं रूपेण वदति, भगवन् भवति प्रसन्ने किम् अस्माकम् अलभ्यं, किन्तु अयं स्व विषमेष्वपि मां न जहाति, आश्रितत्यागी नारकी स्यादिति
न खलु भवद्भिरपि मादृशेन निवेद्यम्। भगवन् भवति प्रसन्ने भवान् अनुग्रहं करोति चेत् किम् अस्माकम् अलभ्यम्, अस्माकं मादृशानां मानवानाम् अलभ्यं किम् अस्ति, సర్వమపి లభ్యతే ఇత్యర్థః। మాకు పొందబడనిది ఏముంటుంది మీరు అనుగ్రహిస్తే, ఇత్యస్య కః అర్థః, అన్నింటినీ మేము పొందుతాము ఇత్యర్థః। కిం అలభ్యం, అలభ్యమైనది ఏమున్నది, అప్రాప్యం కిమపి నాస్తి। భవాన్ యద్ అనుగ్రహం కరోతి అస్మాకం అప్రాప్యం కిమపి నాస్తి, సర్వాణి సర్వమపి ప్రాప్యమేవ భవతి ఇత్యర్థః। किन्तु अयं श्व एकः विषयः अस्ति। कः इत्युक्ते अयं श्व एषः शुनकः विषमेषु अपि कष्टेषु सन्दर्भेषु अपि, विषमेषु नाम कष्टेषु अपि मां न जहाति, मां न त्यजति। जहाति त्यजति, मां न जहाति। मया सह भूलोकतः आगच्छन्नेव अस्ति एषः शुनकः। आश्रितत्यागी, इदानीम् अहं भवान् विमानम् आनीतवान् इति कारणतः अहं विमानम् आरुह्य आगच्छामि चेत् एतं शुनकम् अहं त्यक्तवान् भवामि। आश्रितत्यागी एषः शुनकः माम् अनुसृत्य, मम अनुसरणेन एतावत्पर्यन्तम् अत्र आगतवान्। इदानीम् अहम् एतं त्यक्त्वा भवता सह आगच्छामि चेत् आश्रितपरित्यागी महापापी भवति, तस्य नरके निवासः भवति। अतः अहं शुनकं त्यजामि चेत् भवता सह आगन्तुं कथमर्हामि स्वर्गलोकं प्रति? नास्ति, नरकं प्रति गच्छेयमहम्। अतः मया सह एषः शुनकः अपि आगच्छति, कृपया भवान् अङ्गीकरोतु इति पृच्छति तम्। आश्रितत्यागी नारकी, नरकनिवासी इत्यर्थः। स्यात् नरकनिवासी भविष्यति इति न खलु भवद्भ्यः अपि మీకు కూడా మాదృశేన నాలాంటి వాడి చేత నా నివేద్యం చెప్పకూడదు। మీలాంటి వారికి నేను చెప్పడం ఏంటండి, ఆశ్రయించిన వాళ్ళని వదిలిపెట్టేస్తే నరకానికి వెళ్ళాల్సి ఉంటుంది అని। ఇప్పుడు మీరు ఈ విమానం ఎక్కండియా అంటే, నేను కుక్కను వదిలిపెట్టి నేను విమానం ఎక్కానంటే నేను స్వర్గలోకానికి రావడానికి ఎలా పనికొస్తాను? కుక్కను వదిలేశాను కాబట్టి ఆశ్రిత త్యాగం చేశాను, ఆశ్రయించిన వాళ్ళని వదిలేశాను కాబట్టి నేను నరకానికి వెళ్ళాలి అప్పుడు। కాబట్టి అది కుదరదు కదండి। ఇలాంటి ధర్మ సందేహాల గురించి మీకు చెప్పాల్సినంత అవసరం నాకు లేదు కదండి, మీకు చెప్పాల్సిన అవసరం లేదు కదండి నాలాంటి వాళ్ళు అని అంటున్నాడు। తత్ ప్రసీదంతు భవంతః శునా ప్రసితచిత్తే మయి, భవంతః ప్రసీదంతు, మీరు నా యందు అనుగ్రహం చేయండి। భవంతః మయి అనుగ్రహం కుర్వంతు। శునా ప్రసితచిత్తే, ఏషः శునకः మమ మనసి స్థానం ప్రాప్తవాన్ అస్తి, తేన సహ విమానమారోఢుం భవాన్ అనుగ్రహం కరోతు। ఏవం సప్రశ్రయం తేన యాచితః శతక్రతుః ప్రత్యూచే। అనేన ప్రకారేణ సప్రశ్రయం సవిశ్వాసం తేన యుధిష్ఠిరేణ యాచితః ప్రార్థితః శతక్రతుః ఇంద్రః ప్రత్యూచే, సమాధానం ఉక్తవాన్।
నను రాజన్ ధర్మజ్ఞస్య తవాపి కథమయం దురభినివేశः కిం న విదితం త్వయా స్వవతాం స్వర్గద్వారం సంవృతమితి తదలమస్మిన్ గతిబంధిని అభిమానేన ఏవం పరిహృత్య స్వైరం స్వర్గమాప్నుహి इति। इंद्रः उक्तवान् राजन् धर्मज्ञस्य तवापि किमयं भवान् धर्मज्ञः अस्ति, धर्मं सम्यक् जानाति, कः नियमः स्वर्गे इत्युक्ते स्ववतां यस्य शुनकः अस्ति शुनकेन सह अहम् आगच्छामि इत्युक्ते स्वर्गद्वारं न विवृतं, भवतः स्वर्गद्वारं विवृतं न भवति, తెరిచి ఉండదు। కుక్కను వెంట పెట్టుకొని వచ్చేవారికి స్వవతాం స్వర్గద్వారం సంవృతం భవతి, మూసి ఉంటుంది। స్వవతాం కుక్కను కలిగి ఉన్న వారికి స్వర్గద్వారం స్వర్గలోకం యొక్క ద్వారము సంవృతం మూసినదిగా ఉంటుంది, అంటే స్వర్గద్వారము తెరుచుకోదు ఇది అర్థం। ధర్మజ్ఞస్య తవాపి కథం అయం దురభినివేశः, ఏతాదృశ దురభిమానः किमर्थं? शुनकः इत्युक्ते तत्र दया अस्ति चेत् किञ्चित् किमपि खादितुं ददातु, किन्तु स्वर्गमपि नयामि शुनकम् इति किमर्थं चिन्तयति भवान्? तथा चिन्तयति चेत् तद् दुरभिनिवेशः भवति। अतः भवान् धर्मज्ञः अस्ति, भवतः कृते मया वक्तव्यं वा इति वदति। त्वया न विदितं, भवता न ज्ञातं वा? ये शुनकवन्तः सन्ति तेषां स्वर्गलोके द्वारं संवृतं भवति, विवृतं न भवति इति। तदलमस्मिन् गतिबन्धिनि నీ గమనాన్ని అడ్డుకట్టేది। భవతః గమనస్య ఆతంకకారిణి ఏతస్మిన్ శునకే అలం, కిమలం? అభిమానేన అలం, అభిమానము చాలు। ఏవం రూపేణ వయం తెలుగు భాషాయాं ప్రథమా విభక్తిం వదామः, సంస్కృతే చేత్ తృతీయా విభక్తౌ వదామः। అభిమానేన అలం, అభిమానేన ఇది తృతీయ। ఏనం పరిహృత్య, ఏతం శునకం విహాయ వదిలేసి, స్వైరం స్వేచ్ఛయా స్వర్గమాప్నుహి, స్వర్గలోకం ప్రాప్నోతి। शुनकः आवश्यकः वा स्वर्गलोकः आवश्यकः वा? किं चिन्तयति भवान्? शुनकं स्वर्गलोकं प्रति आनयामि इत्युक्ते कोऽपि अङ्गीकरोति वा? शुनकं स्वीकृत्य आगच्छति चेत् भवतः स्वर्गलोकद्वारं संवृतं भवति, विवृतं न भवति। अतः एषः शुनकः भवतः स्वर्गलोकगमनस्य आतंकं करोति। अतः त्यजतु एतं, त्यक्त्वा स्वर्गलोकम् आगच्छतु इति साक्षात् देवेन्द्रः सूचयति। एवं बहुविधैरपि वाक्यैः स्वाश्रितत्यागेन स्वसुखम् अभिनन्दति तस्मिन् धर्मसुते तच्छवरूपं परित्यज्य स्वरूपं गृह्णन् धर्मराजः सादरं तमाह वत्स युधिष्ठिर। अनन्तरं
धर्मराजः किं कृतवान्, धर्मराजः किम् उक्तवान्, देवेन्द्रः किम् उक्तवान्, अनन्तरकथा कथं गच्छति इति विशेषांशान् स्वस्तनपाठे वयं जानीमः। अद्यतनपाठं